भ्यो नमो नमः। अहं रुद्राष्टाध्यायी षष्ठाध्याये पंचम मंत्रः व्याख्यां करोमि। ओम विनियोगः त्र्यम्बकमित्यस्य वसिष्ठ ऋषिः ब्राह्मी दृष्टुप्छन्दः रुद्रो देवता परिक्रमणे विनियोगः मंत्रः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनं वा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः। ॐ भाष्यं सुगन्धिं दिव्यगन्धयुक्तं पुष्टिवर्धनं धनधान्यादिसम्पद्वृद्धिकर्तारं त्र्यम्बकं त्रिनेत्रभूषितं त्रैलोक्यशङ्करं शङ्करं यजामहे अर्चयामः। ततः मृत्योकालमृत्ययोः मुक्षीयः मुक्तो भूषाशं केन प्रकारेण तद्दृष्टान्तरूपेण उदाहृते इव यथा उर्वारुकं कर्कटीफलं सुपक्वं यद्बन्धनात् वृन्तात् स्वयमेव पृथक् भवति तद्वत् त्र्यम्बकप्रसादात् महापीत्याशयः। अथ यजमानकन्यका अपि शिवमुपासन्ते प्रतिवेदनं प्रत्युर्लम्भायितारं सुगन्धिं दिव्या परिमलसनाथितं त्र्यम्बकं शिवं यजामहे पूजामहे पूजयामः इति परिजनेभ्यः मात्रे पित्रे भात्रे क्षेयः मुक्ता भूयास्मा उत विवाहानन्तरं पत्युः मा मुक्ता भूयास्मा। ओम नमो नमः।